ओम श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकपञ्चाशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकपञ्चाशे पाठे तत्र अस्माभिः एकहलमध्यनादेशादेर्लिटि इति सूत्रस्य अर्थः दृष्टः। ल्यण्निमित्तादेशादिकं न भवति यदङ्गं तदवयवस्य असंयुक्तहल्मध्यस्थस्य अकारस्य एकारः स्यात् अभ्यासलोपश्च कितिलिटि इति सूत्रस्य अर्थः दृष्टः। तत्र ततः प्रसङ्गानुरोधेन अग्रे पठिष्यमाणं सूत्रान्तरं नाम एत्वाभ्यासलोपार्थं सूत्रार्थम् अत्रैव एकम् इतोपि उक्तं थलिचसेटि तदपि पठितं। तस्य अर्थः दृष्टः प्रागुक्तं स्यात् नाम एत्वाभ्यासलोपौ सेटिथलिपरतः अपि भवतः। तस्य पेचितः इत्यादीनि रूपाणि अत्रैव अस्माभिः सामान्येन स्मृतानि च। ततः तत्र केचन सिद्धान्तः अपि पठिताः। नाम आदेशश्च इह वैरूप्यसम्पादक एव आश्रीयते। नाम दध इत्यत्र दकारस्य दकारः इत्येव आदेशः झलां झष् झषि क्षन्तव्यः अभ्यासे चर्चा इत्यनेन भवति। तर्हि तादृश आदेशत्वम् अत्र न विवक्षितं वर्तते। प्रकृते तु आदेशः नाम विरूपः एव ग्राह्यः। नाम तस्य अङ्गस्य आदिः यः आदेशः स्यात् सः वर्णान्तरेण स्यात्। यः तत्र वर्णः आदौ एव अस्ति तद्वर्णत्वेन तु सः आदेशः न स्यात्। तत्र सूत्रकारेण एव अयं विषयः ज्ञापितः वर्तते। इदमपि तत्र उक्तं शसितद्योः प्रतिषेधवचनात् ज्ञापकात् इति। नाम शस् अपि च दद् इत्यनयोः प्रतिषेधवचनात् इदं ज्ञाप्यते इति भावः। ततः तत्र उक्तं तेन प्रकृतिजश्चरां तेषु सत्स्वपि एत्वाभ्यासलोपौ स्तः एव इति। देधे देधाते देधिरे इति इमानि रूपाणि अस्माभिः लिटः सम्बन्धीनि अत्र सर्वाणि अपि रूपाणि साधितानि। सम्यक्। तदनन्तरं तत्र अतः इति कुतः उक्तं नाम एकहलमध्यनादेशादेर्लिटि इत्येव कुतः नोच्यते इति चेत् तथा यदि अतः इति पदग्रहणं न क्रियेत तर्हि अद्भिन्नः यः शब्दः यः वर्णः इकारः उकारः वा तस्यापि नाम तादृशधातुसन्दर्भे अपि एत्वाभ्यासलोपौ स्यातां। तेन दिदिवतुः इति इष्टं न स्यात्। देवतुः इति किमपि अनिष्टः प्रयोगः तत्र सिद्धः स्यात्। स चायमनिष्टः प्रयोगः न लभ्येत यथा तदर्थं तत्र अतः इति ग्रहणम् अत एकहलमध्यनादेशादेर्लिटि इत्यत्र उक्तं। नाम अपि च इमानि प्रत्युदाहरणानि थलिचसेटि इति सूत्रसम्बद्धानि अपि भवन्त्येव। यतोहि अत एकहलमध्यनादेशादेर्लिटि इति सूत्रं समग्रम् अपि थलिचसेटि इत्यत्रापि अनुवर्तते इति भावः। अतः एते अवधेयाः अंशाः थलिचसेटि इति सूत्रविषयकाः अपि भवन्ति इत्यपि अस्माभिः स्मर्तव्यम्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। देध इति दध दध ए इति स्थिते दकारात् अकारस्य एत्वे अभ्यासलोपे च रूपम् असंयोगाल्लिट्कित् इति कित्वम् इह बोध्यं। देधिर इति देधिषे देदाथे देधित्वे देधे
देधिवहे देधिमहे इति रूपाणि सम्भवन्ति इति भावः। दिदिवतुरिति दिवधातोः अतुसि द्वित्वे हलोर्मध्ये अतो भावादित्वाभ्यासलोपो नेति भावः। तपरः किम् इत्यतः तु अग्रे पठनीयम् अस्ति। एतावान् विषयः अस्माभिः गते पाठे तत्र पठिता। तत्र आम् नाम अयं पाठः अस्माकं क्रमे भुवादिप्रकरणस्य 51 पाठः सम्पन्नः। अधुना तावत् भुवादिप्रकरणस्यास्य अस्माकं क्रमे 52तमः पाठः अथवा 52 पाठः अत्र आरब्धो भवति। सम्यक्। अपि च दधधातोः अन्यानि रूपाणि नाम अन्येषु लकारेषु यानि रूपाणि भवन्ति तानि अपि अस्माभिः सकृदत्र द्रष्टव्यानि। सम्यक्। लिटं यावदेव उक्तानि अग्रिमप्रत्युदाहरणस्य दर्शनात् पूर्वं लिटः अग्रे ये लकाराः वर्तन्ते तेषु लकारेषु अपि रूपाणि पश्येम। लुटिका कथं रूपाणि? दधिता दधितारौ दधितारः दधितासे दधिता साथे दधिता द्वे दधिताहे दधिता स्वहे दधिता स्महे एवं रूपाणि। सम्यक्। ततः लृट् लकारः दधिष्यते दधिष्येते दधिष्यन्ते दधिष्यसे दधिष्येथे दधिष्यध्वे दधिष्ये दधिष्यावहे दधिष्यामहे एवं रीत्या रूपाणि। ततः लोट् लकारे एवं खलु दधताम् एवं खलु दधतां दधेतां दधन्तां दधस्व दधेथां दधध्वं दधै दधावहै दधामहै। ततः लङ्लकारः भवति अदधता अदधेताम् अदधन्ता अदधथाः अदधेथाम् अदधध्वम् अदधे किम् उत्तमपुरुषस्य एकवचने अदधे अदधावहि अदधामहि। लिङ्लकारे दधेत दधेयातां दधेरन् दधेथाः दधेयाथां दधेध्वं दधेय दधेवहि दधेमहि। आशीर्लिङ्लकारे दधिशीष्ट दधिषीयास्तां दधिषीरन् दधिशीष्ठाः दधिषीयास्थां दधिषीध्वम् एवं खलु। प्रकृते धत्वन्न इति पूर्वं पठितमस्ति। ततः दधिषीय दधिषीवहि दधिषीमहि इति आशीर्लिङ्लकारे भवति। तदनन्तरं लुङ्लकारः एवं खलु। कथं तत्र अदधिष्ट अदधिषाताम् अदधिषत एवं खलु। अदधिष्ठाः अदधिषाथाम् अदधिढ्वम् अदधिषि अदधिष्वहि अदधिष्महि एवं रीत्या लुङि रूपाणि। लृङि कथं? लृङि तत्र अदधिष्यत अदधिष्येताम् अदधिष्यन्त अदधिष्यथाः अदधिष्येथाम् अदधिष्यध्वम् अदधिष्ये अदधिष्यावहि अदधिष्यामहि इत्यादीनि रूपाणि प्रकृते लृङ्लकारे च भवन्ति। सम्यक्। एतानि ह्यः नोक्तानि इति कृत्वा अधुना आवृतानि। भवन्तः अपि मया सह आवर्तनं कुर्वन्तः स्युः इति चिन्तयामि। अतः वयम् इदानीम् अग्रे तत्र अग्रिमप्रत्युदाहरणं प्रकृते चिन्तयामः। किम् अग्रिमं प्रत्युदाहरणम् अत्र उच्यमानम् अस्ति इति व्याख्याता कथयति। आम् अपि च इदमपि उक्तमेव यद्52 पाठस्य अधुना आरम्भः जातः अस्ति। तत्र कथयति व्याख्याता तपरः किम् इति। तपरः किम् इति मूले उक्तं खलु। तपरः किं नाम अत एकहलमध्यनादेशादेर् इत्यत्र तपरकरणं कुतः इति चेत् ररासे इति उच्यते। व्याख्याता कथयति रासृशब्दे नाम कश्चन धातुः रासृशब्दे हृदित् धातुः तस्य रास् इति अवशिष्यते। सम्यक्। ततः उक्तं ततः कथयन् अस्ति भ्वादिः आत्मनेपदी
नाम रास इति धातुः भुवादिप्रकरणे भवति, अयम् अपि च आत्मनेपदी अयं धातुः भवति। ततश्च अग्रे उच्यते अत्र हल्मध्यस्थ अवर्णस्य नाम ररासे इति रूपं भवति। रास ए इत्यवस्थायां तदेव कथ्यते हल्मध्यस्थ आवरणस्य ह्रस्वत्वाभावात्, नाम र अपि च रेफः अपि च सकारः अनयोः मध्ये आ इति वर्तते, स च ह्रस्वः न, एवं खलु कथयति। ह्रस्वत्वाभावात् एत्वाभ्यासलोपौ नेति भावः, एत्वाभ्यासलोपौ अपि न भवतः, अन्यथा रेसे इति अनिष्टं रूपं भवति स्म, परन्तु ररासे इत्येव तत्र रूपं भवति इति भावः। सम्यक्। अग्रे कथयति एक इत्यादि किम्, एवं खलु। नाम एकहल्मध्ये इत्युक्तं खलु व्याख्याता, तदेव नाम प्रश्नस्य अर्थं बोधयन्नस्ति व्याख्याता। एकहल्मध्यस्थस्येति किमर्थमित्यर्थः, नाम एतत् कुतः उच्यते इति। तर्हि तत्र कथयति तत्र मूले तत् सरतुः इत्यस्ति। प्रथमपुरुषस्य द्विवचने इदं क्रियापदं भवति। तत्र कथयति सर छद्मगतौ धातुः अस्ति कः, सर छद्मगतौ कथयति लिटः अतुसि, नाम लिट् इत्यस्य स्थाने अतुस् इति आदेशं कुर्मः। द्वित्वे अभ्यासाकारस्य, नाम अभ्यास अकारः यः वर्तते त्सर् इत्यत्र, नाम त्सर् त्सर् अतुस्, त्सर् इत्यत्र अभ्यासे यः अकारः वर्तते तस्य अकारस्य न असंयुक्तहल्मध्यस्थत्वम् इति भावः। नाम तत्र विद्यमानः यः हल् वर्तते, नाम अकारः यः वर्तते सः असंयुक्तहल्मध्यस्थः न वर्तते, यतोहि त्सर् इत्यत्र अकारात् परतः तु असंयुक्तः हल् वर्तते कः, रेफः, परन्तु तस्मात् अकारात् पूर्वम् असंयुक्तः हल् नास्ति, तत्र हल् द्वयं वर्तते। किं तद्, त अपि च स, त्स, एवं खलु। अतः तादृशसंयुक्तहल् मध्यस्थः यदि अयम् अकारः भवति तत्र तु एत्वाभ्यासलोपौ नैव प्रवर्तेते इति अत्र उच्यते। सम्यक्। इति इदमपि प्रत्युदाहरणम् अत्र स्पष्टं भवति। अग्रे उच्यते अनादेशादेः किम् इति अस्ति खलु। तर्हि तत्र प्रत्युदाह्रियते चकणतुः, नाम अनादेशादेः इति, नाम तद् लिण्निमित्तादेशादिकं न भवति यदङ्गं, परन्तु यत्र तु यदङ्गं तु लिणनिमित्तादेशादिकं भवति तत्रापि एत्वाभ्यासलोपौ न। चकणतुः इत्यत्र लिणनिमित्तादेशादिकम् अङ्गम् अस्ति। कथमस्ति तत् पश्यन्तु व्याख्यातारं। कथयति कणशब्दे लिटः अतुसि, एवं किल, लिटः स्थाने अतुस् भवति द्वित्वे, कणकण अतुस्, कुहोश्चुः इति, नाम द्वित्वानन्तरम् अभ्यासकार्यं भवति खलु। ककण अतुस् चकण अतुस्, कुहोश्चुः इति ककारस्य च्युत्वेन, ककारस्य च्युत्वेन चकारः, नाम प्रकृते अभ्यासस्य यः ककारः वर्तते तस्य स्थाने चकारः भवति, एवं खलु कथयति। तथा च वैरूप्यसम्पादकात्, वैरूप्यसम्पादकात् एषादित्वात्, नैव सम्पादक आदेशादित्वात्, एवं विभज्य पठनीयं। तथा च वैरूप्यसम्पादकादेशादित्वात् एत्वाभ्यासलोपौ नेति भावः, नाम प्रकृते वैरूप्यादेशः अङ्गस्य जातः वर्तते इति भावः। अतः प्रकृते एत्वाभ्यासलोपौ अपि न भवतः, अन्यथा अत्र केणतुः इति अनिष्टं रूपं लभ्यते स्म, परन्तु रूपं तु चकणतुः इत्येव अपेक्षितम् इति एतदर्थं तत्र अनादेशादेः इत्युक्तम्। सम्यक्। अग्रे कथयति व्याख्याता अथ लिणनिमित्तादेशादिकम् इत्यत्र लिणनिमित्तेत्यस्य प्रयोजनमाह, एवं खलु।
किमाह लिटेति मूलयुक्तं खलु लिटा आदेशविशेषणात् इह स्यादेव नेमिथ सेथे इति पश्यन्तु नेमिथ इत्यत्र मूलतः कः धातुः णमु प्रह्वत्वे शब्दे च एवं किल अयं नाम अत्र उकारस्य इतसंज्ञा भवति णकारः यः वर्तते तस्य तत्र णकारस्य स्थाने नकारः आगच्छति सूत्रं तत्र भवति णोनः तदेव कथयन्नस्ति णोनः इति णत्वम् एवं खलु कथयति तर्हि धातुः कः लब्धः भवति एतावता नम् इति सम्यक् ततः कथयति नम् थल् नाम नम् सिप् भवति सिपः स्थाने थल् भवति परस्मैपदानां णलथुसु स्थलतुसुणल्वमाः नम् थल् इट् नम् इ थ द्वित्वे नम् इथ कथयति नत्व सम्पन्न नकारादेशादित्वे अपि नाम प्रकृते अङ्गस्य आद्यस्य नकारादेशः जातः वर्तते यतोहि मूलतः तत्र णम् इति धातुः आसीत् तत्र णकारस्य नकारादेशः जातः वर्तते परन्तु कथयति तथापि नाम एतादृश आदेशत्वे अपि नस्य लिणनिमित्तकत्वाभावात् नाम तत्र यः नकारः वर्तते तस्य लिणनिमित्तकत्वं न भवति एवं खलु नाम सः णोनः इति सूत्रं लिटं निमित्तीकृत्य न प्रवर्तते एवं खलु कथयति लिणनिमित्तकत्वाभावात् लिणनिमित्तकादेशादित्वाभावात् नत्वस्य लिणनिमित्तकत्वाभावात् लिणनिमित्तकादेशादित्वाभावात् नाम तत्र णकारस्य स्थाने यद् नत्वं जातं वर्तते तद् लिटं निमित्तीकृत्य न जातं वर्तते अतः अयम् आदेशः नाम णकारस्य स्थाने जातः यः आदेशः सः आदेशः लिणनिमित्तादेशः नास्ति अभावात् एत्वाभ्यासलोपौ निर्बाधौ इति भावः अतः प्रकृते एत्वाभ्यासलोपौ भवत एव इति अतः नेमिथ अभ्यासस्य लोपः असंयुक्तहल्मध्यस्थस्य अकारस्य एत्वं नेम इथ नेमिथ इति रूपं सिद्ध्यति सम्यक् एतादृशम् अवधानम् अग्रे अपि कर्तव्यं ततः सेह इति कथयति तत्र कथयति शः मर्षणे इति तस्य कथयति धात्वादेः शस्सः नाम सेः इत्यस्य रूपसिद्धिं कथयन्नस्ति तत्र नाम अत्र द्वित्वं भवति सः ए नाम लिटः स्थाने तस्य स्थाने एष् इति आदेशः एत्वाभ्यासलोपौ भवतः सेह ए सेहे इति भवति कथयति इति सत्त्वे नाम धात्वादेशस्य इत्यनेन सत्त्वं विधीयते शः इति धातोः षकारस्य सकारः भवति इति सत्त्वे लिटि द्वित्वे सत्त्वसम्पन्नसकारादेशादित्वे अपि नाम प्रकृते मूलतः षकारः आसीत् तस्य स्थाने सकारादेशः कृतः चेदपि सत्त्वस्य नाम सकारत्वस्य लिणनिमित्तकत्वाभावात् नाम लिट तत्र सत्त्वं कर्तुं लिटः किमपि तत्र योगदानं नास्ति तन्निमित्तं तत्र नास्ति कथयति लिणनिमित्तकादेशादित्वविरहात् एवं खलु नाम लिटं निमित्तीकृत्य प्रकृते अयम् आदेशः न जातः वर्तते इति कारणात् अभावत्व नाम लिण्निमित्तादेशादित्वा लिणनिमित्तकादेशादित्वविरहात् विरहात् नाम तद् अभावात् तद्राहित्यात् इति भावः एत्वाभ्यासलोपौ निर्बाधौ इति भावः नाम एत्वाभ्यासलोपौ अत्र निर्बाधौ भवतः एव तत्र यः कोऽपि या कापि बाधा न भवति अतः सेहे इति रूपं साध्यते ओह् आम् अन्यानि रूपाणि अधुना कथयन्नस्ति क्षन्तव्यः मया व्याख्यातारम् अदृष्ट्वा पूर्वमेव उक्तानि अतः चिन्ता नास्ति पूर्वमुक्तानि अधुना उक्तानि समानः एव विषयः लुटः दधिता लृटः दधिष्यते लोटः दधतां
लङः अदधत, लिङः दधेत, आशीर्लिङः दधिशिष्ट, लुङः अदधिष्ट, लृङः अदधिष्यत इति अन्यानि अपि रूपाणि अधुना समग्रमपि तत्र अत एकहलमध्यनादेशादेर् लिट् इति सूत्रं व्याख्याय व्याख्याता अधुना कथयन् अस्ति। तानि च अस्माभिः अत्र बुद्धौ स्थापनीयानि, उक्तानि चापि अस्माभिः। सम्यक्। अत्र एकमेकमेव रूपं प्रदत्तम्, अस्माभिस्तु सर्वस्यापि रूपस्य तत्र नाम सिद्धिः कृता इति भावः। समीचीनं। तर्हि दधधातौ यः विशेषः भवति सोऽपि अत्र सम्पन्नः, परन्तु अत एकहलमध्यनादेशादेर् लिटि इति सूत्रस्य तु पुनः पुनः अग्रे आवश्यकता भविष्यति। अतः तस्य अर्थं दलप्रयोजनसहितं सिद्धान्तपूर्वकञ्च वयं बुद्धौ स्थापयामः, येन अग्रे सरलता भवेत्। समीचीनम्। अस्तु। ततः अत्र किम् अग्रे अस्ति उच्यमानम् इत्यपि पश्यामः। आम्, स्कुदीति। तत्र कथयन्नस्ति, स्कुदि आप्रवणे नवमः धातुः भवति। आप्रवणं नाम किम् इत्यपि कथयन्नस्ति। आप्रवणं मूले पश्यन्तु। आप्रवणम् उत्प्लवनम् उद्धरणं च। नाम आप्रवणम् इत्यस्य अर्थद्वयम्, उत्प्लवनम् उद्धरणं च। कथयति व्याख्याता, उत्प्लवनम् उत्प्लुत्य गमनम्। एवं खलु? नाम तदेव कूर्दनम् इव कृत्वा गमनम् उत्प्लवनम् इत्युच्यते। प्रकृते कश्चन विशेषः पठनीयः वर्तते, यतोहि अयं धातुः इदित् वर्तते। इत् यस्य सः, अर्थात् इत् यस्य सः इदित्। इत् अर्थात् ह्रस्वः इकारः, तपरकरणं तत्र अस्ति। इत् यस्य सः इदित्। सम्यक्। अतः इदितां धातूनां विषये कश्चन विशेषः पठनीयः वर्तते। अयमपि विशेषः सर्वत्र अग्रे अस्माभिः स्मर्तव्यः भविष्यति। सूत्रमस्ति, साप्तमिकं सूत्रमस्ति, इदितो नुं धातोः इति। तत्र इदितः इति एकं रूपं वर्तते। षष्ठ्यन्तम् इदं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं। नुम् इति प्रथमान्तं भवति, धातोः इति च षष्ठ्यन्तं पदं भवति। इदितः इति धातोः इत्यस्य विशेषणं भवति। नुम् इति तु विधीयमानं प्रथमान्तं भवति इत्युक्तमेव। सम्यक्। प्रकृते सूत्रेव सूत्रार्थः सन्निहितः वर्तते। व्याख्याता कथयति, इद् ह्रस्वः इकारः, इद् अर्थात् इत् इति। नाम तपरकरणं तत्र वर्तते। जष्ट्वेन इद् इति दकारः श्रूयते व्याख्यायां। वस्तुतः मूलतः तकारान्तः एषः शब्दः। इत् ह्रस्वः इकारः, इत् इत्संज्ञकः यस्य सः इदित्। तस्य इति विग्रहः। एवं खलु? कथयति, इत्संज्ञक इदन्तधातोः इत्यर्थः। नैव, इत्संज्ञके दन्तधातोः। एवं नाम इत्संज्ञके दन्तधातोः इत्यर्थः। नाम इत्संज्ञकः यः धातुः वर्तते, नाम इकारः यस्य धातोः अन्ते इत्संज्ञकत्वेन दृश्यते, श्रूयते वा इति भावः। सम्यक्। यतोहि इत्संज्ञक इदन्तधातोः इति कथने स्वारस्यं किम् अस्ति? यतोहि इत्संज्ञकः यः धातुः, सः इदन्तः तु न भवति, सः तु किमन्तोपि भवितुमर्हति। यतोहि
यथा अयमेव धातुः वर्तते कः स्कुद् धातुः अयं दकारान्तः धातुः वर्तते कुतः इकारस्य इतसंज्ञा भवति इति भावः ओहो अत्र अभिप्रायः अवगतः अधुना वदामि इतसंज्ञक इदन्तधातोः नाम इतसंज्ञकः इकारः अन्ते यस्य धातोः नाम इकारः इत्याख्यः वर्णः इतसंज्ञकः यस्य धातोः अन्ते भवति तादृशस्य धातोः किमपि भवति तत् किं भवति तत्तु अग्रे वक्ष्यते इति अस्याः पङ्क्तेः अभिप्रायः कस्याः इतसंज्ञके दन्तधातोः इत्यर्थः अर्थात् इतोपि सरलतया कथयामि यदि तादृशः धातुः यस्य अन्ते विद्यमानः इकारः इतसंज्ञकः भवति तस्य नुम् वक्ष्यते अग्रे कथयति तेन चक्षिणादौ न दोषः इति चक्षिङ् इत्यस्ति धातुः तत्र चक्ष नाम षकारान्तः सः धातुः तत्र नुम् न भवति कुतः यतोहि तत्र षकारात् परतः विद्यमानः इकारः नाम इवर्णः यः वर्तते सः इतसंज्ञकः स्यात् नाम परन्तु तत्र इकारः अन्ते नास्ति अन्ते तु कः वर्तते ङकारः वर्तते अपि च कदाचित् तत्र अयम् इकारः उच्चारणार्थकः अपि स्यात् तद् अग्रे ज्ञास्यते सम्यक् अतः प्रकृते नाम वस्तुतः इतसंज्ञकः एव स्यात् इत्येव सद्यः स्वीकुर्मः ङकारात् पूर्वं यः इकारः वर्तते सः अन्ते नास्ति अन्ते तु ङकारः अस्ति एवं खलु अतः तत्र अन्ते नास्ति तस्य इकारः इति कृत्वा तत्र नुमागमः न प्रसक्तः भवति इति भावः अथवा यदि उच्चारणार्थकः सः अस्ति अपि च अन्ते अपि नास्ति तर्हि तु उच्चारणार्थकः अस्ति चेत् तर्हि तु तस्य इतसंज्ञा न भवति यदि तर्हि तु नुमागमप्रसङ्गः एव तत्र न स्यात् आम् इतसंज्ञकः अस्ति वा कीदृशः अस्ति वा इति अनुपदमेव अग्रे स्फुटी भविष्यति यदा वयं चक्षिङ् इति धातुं पठिष्यामः प्रायः अदादिगणे पठिष्यते इति चिन्तयामि अस्तु तदेव चष्टे चक्षाते चक्षते इत्यादीनि रूपाणि तत्र साधयिष्यन्ते सम्यक् भवतु अग्रे गच्छामः नुमिमकारः इति नाम नुम् यः विधीयमानः वर्तते एतेन सूत्रेण सः इतसंज्ञकः तत्र मकारः इतसंज्ञकः अस्ति उकारः उच्चारणार्थः नकारात् परतः यः उकारः वर्तते सः तु उच्चारणार्थकः एव केवलः वर्तते मित्वात् अन्त्यात् अचः परः नाम मित् अस्ति एषः नुम् अतः मिदजोऽन्त्यात् परः इति परिभाषाबलात् स्कुद् इत्यत्र अन्त्यः अचकः ककारोत्तरवर्ती उकारः व्यवदेशीवद्भावेन स एव अन्त्यः सः अन्त्यः अपि अतः तस्मात् परतः आगत्य तस्य अवयवत्वेन एषः नुम् तिष्ठति स्कुन्द एवं खलु कथयति स्कुन्दते इति मूले उक्तं खलु क्रियापदम् अस्ति एकमुक्तं स्कुन्दते नाम तदेव नकारस्य नश्चापदान्तस्य इति अनुस्वारः परसवर्णः नाम नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः भवति स्कुन्द तदनन्तरं तस्य अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णत्वे सति पुनः नकारः एव लभ्यते अतः स्कुन्द् इति तप्रत्ययः शप् एत्वं स्कुन्दते इति रूपं सिद्धं भवति लट्लकारे प्रथमपुरुषे एकवचने कथं रूपाणि स्कुन्दते स्कुन्देते स्कुन्दन्ते स्कुन्दसे स्कुन्देथे स्कुन्दध्वे स्कुन्दे स्कुन्दावहे स्कुन्दामहे इति लट्लकारे रूपाणि भवन्ति अग्रे कथयति
चुस्कुन्द इति मूले एकं रूपं दत्तं वर्तते चुस्कुन्दे कथयति लिटि द्वित्वे नाम स्कुन्द स्कुन्द त स्कुन्द स्कुन्द त स्थाने ए आदेशः स्कुन्द स्कुन्द ए कथयति शर्पूर्वाः खयः इति अभ्यासे ककारः शिष्यते एवं खलु हलादिशेषः न भवति अत्र षट्पूर्वाः खयः इत्येव भवति यतोहि तस्य अत्र सर्वाणि निमित्तानि वर्तन्ते अतः हलादिशेषः इति बाधितः भवति इति सूत्रं बाधितं भवति तत्र षट्पूर्वाः खयः इत्यनेन सम्यक् कथयति लिटि द्वित्वे षट्पूर्वाः खयः इति अभ्यासे ककारः शिष्यते तर्हि का स्थितिः जाता कुस्कुन्दे कुस्कुन्द ए कुहोश्चुः इति तस्य कुत्वेन चकारः चुस्कुन्दे इति रूपं भवति एवं खलु तर्हि अन्यानि रूपाणि कथं चुस्कुन्दे चुस्कुन्दाते चुस्कुन्दिरे चुस्कुन्दिशे चुस्कुन्दाथे चुस्कुन्दित्वे चुस्कुन्दे चुस्कुन्दिवहे चुस्कुन्दिमहे लुट् स्कुन्दिता स्कुन्दितारो स्कुन्दितारः एवं किल ततश्च स्कुन्दितासे स्कुन्दितासाथे स्कुन्दिताध्वे स्कुन्दिताहे स्कुन्दितासाथे क्षन्तव्य स्कुन्दितास्वहे स्कुन्दितास्महे लृट् स्कुन्दिष्यते स्कुन्दिष्येते स्कुन्दिष्यन्ते स्कुन्दिष्यसे स्कुन्दिष्येथे स्कुन्दिष्यध्वे स्कुन्दिष्ये स्कुन्दिष्यावहे स्कुन्दिष्यामहे लोट् स्कुन्दतां स्कुन्देतां स्कुन्दन्तां स्कुन्दस्व स्कुन्देथां स्कुन्दध्वं स्कुन्दै स्कुन्दावहै स्कुन्दामहै एवं किल लङ् अस्कुन्दत अस्कुन्देताम् अस्कुन्दन्त अस्कुन्दथाः अस्कुन्देथाम् अस्कुन्दध्वम् अस्कुन्दे अस्कुन्दावहि अस्कुन्दामहि विधिलिङ् स्कुन्देत स्कुन्देयातां स्कुन्देरन् स्कुन्देथाः स्कुन्देयाथां स्कुन्देध्वं स्कुन्देय स्कुन्देवहि स्कुन्देमहि सम्यक् ततः आशीर्लिङ् स्कुन्दिशीष्ट स्कुन्दिशीयास्तां स्कुन्दिशीरन् स्कुन्दिशीध्वं क्षन्तव्य स्कुन्दिशीष्ठाः स्कुन्दिशीयास्थां स्कुन्दिशीध्वं स्कुन्दिशीय स्कुन्दिशीवहि स्कुन्दिशीमहि लुङ् लुङि अस्कुन्दिष्ट अस्कुन्दिषाताम् अस्कुन्दिषत अस्कुन्दिष्ठाः अस्कुन्दिषाथाम् अस्कुन्दिष्ठ्वम् अस्कुन्दिषि अस्कुन्दिष्वहि अस्कुन्दिष्महि लृङ्लकारः अस्कुन्दिष्यत अस्कुन्दिष्येताम् अस्कुन्दिष्यन्ता एवं खलु अस्कुन्दिष्यथाः अस्कुन्दिष्येथाम् अस्कुन्दिष्यध्वम् अस्कुन्दिष्ये अस्कुन्दिष्यावहि अस्कुन्दिष्यामहि इति इमानि च रूपाणि तत्र सिद्धानि भवन्ति सम्यक् अतः इतः अग्रे ये ये इदितः सन्ति धातवः तेषां धातूनां तत्र नुमागमः अवश्यम् अस्माभिः चिन्तनीयः कथयति अग्रे अग्रिमं धातुं पठति व्याख्याता श्विदीति मूले उक्तं खलु किं श्विदि श्वैत्ये इति श्वैत्यार्थे श्विद् इति नाम श्विदि श्विदि इदित् धातुः यः अस्ति सः धातुः श्वैत्यार्थे भवति श्वैत्यं श्वैत्यकरणम् इति एवं खलु नाम श्वेतस्य भावः श्वैत्यम् इति तत्र अर्थः अवगन्तव्यः अतः तादृशश्वैत्यकरणार्थे अयं धातुः भवति कथयति अकर्मक इति मूले उक्तं खलु आम् तत्र अकर्मकः व्याख्याता कथयति कथम् अकर्मकः इति श्वैत्यस्य धात्वर्थेनोपसङ्ग्रहादिति भावः नाम यथा तदेव यथा तत्र स्पर्धधातुसन्दर्भे अस्माभिः पठितं खलु तद्वदेव प्रकृते अपि
नाम धात्वर्थेन उपसङ्ग्रहबलात् कर्मणः उपसङ्ग्रहः कृतः भवति इति कृत्वा तत्र अकर्मकः अयं धातुः प्रयुज्यते। ततः किं? ततश्च श्विन्दयति देवदत्तं यज्ञदत्तः इत्यादौ गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणिकर्तासनौ इति इत्यादिना अकर्मककार्यं द्वितीया भवति। श्वेति भवनं वा श्वैत्यम् एवं खलु। अश्वेतं श्वेतं भवति, श्वेती भवति, श्वेती भवनं, तद् श्वैत्यम् इत्युच्यते। सम्यक्। अतः तदेव एतादृशः विचारः स्पर्धधातुसन्दर्भे अपि पठितः। स एव विचारः प्रकृते अपि वर्तते। नाम धात्वर्थेन उपसङ्ग्रहात् प्रकृतेः, कर्मणः धात्वर्थे एव उपसङ्ग्रहात् इत्यर्थः। नाम इति कारणात् प्रकृते तत्र धातुः अयम् अकर्मकः भवति इति कृत्वा गतिबुद्धिप्रत्यवसानार्थ इत्यत्र अकर्मकत्वम् आश्रित्य अण्यन्तावस्थायां विद्यमानः कर्ता अण्यन्तावस्थायां कर्मत्वं भजते इति तत्र उच्यते। सम्यक्। ततः अग्रे कथयति श्विन्दत इति। नाम लट्लकारस्य प्रथमपुरुषस्य एकवचने श्विन्दते इति रूपम् उक्तं वर्तते। कथयति व्याख्याता श्वेति भवति इत्यर्थः। श्विन्दते अर्थात् श्वेति भवति। कथयति इदित्वान्नुं नाम श्विद् धातुः वर्तते। इकारस्य इतसंज्ञा भवति, अतः अत्र नुम् आगत्य तिष्ठति। अतः श्विन्दते इति रूपं। नाम तदेव अनुस्वारपरसवर्णौ, नाम नुमः अनुस्वारः भवति, परसवर्णत्वं भवति, अतः श्विन्दते इति रूपं सिद्धं भवति। तर्हि लटि कथं? श्विन्दते, श्विन्देते, श्विन्दन्ते, श्विन्दसे, श्विन्देथे, श्विन्दध्वे, श्विन्दे, श्विन्दावहे, श्विन्दामहे। एवं खलु। ततः अग्रे उच्यते शिश्विन्द इति मूले लिटः अपि रूपमेकं प्रदत्तं वर्तते। शिश्विन्दे। व्याख्याता कथयति नुमि कृते गुरुमत्वे अपि इजादित्वाभावात् आम्नेति भावः। नाम नुम् यदा भवति तदा अयं धातुः गुरुमान् सम्पद्यते। यतोहि संयोगे परे श्वि इत्यत्र इकारः यः वर्तते सः गुरुसंज्ञकः सम्पद्यते। परन्तु गुरुमान् अस्ति चेदपि पर्याप्तं नास्ति, इजादिः अपि सः धातुः अपेक्षितः भवति। अतः एव तत्र इजादेश्च गुणतो नृच्छः इत्यनेन सूत्रेण आम् प्रत्ययः भवति। परन्तु तादृशी योग्यता अत्र नास्ति, नाम तादृशी अर्हता अत्र नास्ति इति कृत्वा आमः अनुप्रयोगः अत्र न भवति। अन्यथा श्विन्दाञ्चक्रे इत्यादीनि किमपि अनिष्टानि रूपाणि लभ्यन्ते स्म इति भावः। परन्तु रूपाणि तु तत्र श्विन्दते, शिश्विन्दे इत्यादीनि एव अपेक्षितानि वर्तन्ते। तर्हि लिटि कथं रूपाणि? शिश्विन्दे, शिश्विन्दाते, शिश्विन्दिरे, शिश्विन्दिशे, शिश्विन्दाथे, शिश्विन्दिध्वे, शिश्विन्दे, शिश्विन्दिवहे, शिश्विन्दिमहे। एवं रीत्या लिटि रूपाणि भवन्ति। लुटि श्विन्दिता, श्विन्दितारौ, श्विन्दितारः, श्विन्दितासे, श्विन्दितासाथे, श्विन्दितासे, श्विन्दितासाथे, श्विन्दिताध्वे, श्विन्दिताहे, श्विन्दितास्वहे, श्विन्दितास्महे। सम्यक्। तदनन्तरं तत्र नाम अयं तु लकारः तत्र सम्पन्नः। लुट् लृटि श्विन्दिष्यते, श्विन्दिष्येते, श्विन्दिष्यन्ते, श्विन्दिष्यसे, श्विन्दिष्येथे, श्विन्दिष्यध्वे, श्विन्दिष्ये, श्विन्दिष्यावहे, श्विन्दिष्यामहे। लोटि श्विन्दतां, श्विन्देतां, श्विन्दन्तां, श्विन्दस्व, श्विन्देथां, श्विन्दध्वं, श्विन्दै, श्विन्दावहै, श्विन्दामहै। सम्यक्। लङ्लकारे अश्विन्दत, अश्विन्देताम्, अश्विन्दन्त, अश्विन्दथाः, अश्विन्देथाम्, अश्विन्दध्वम्, अश्विन्दे, अश्विन्दावहि, अश्विन्दामहि। विधिलिङि श्विन्देत, श्विन्देयातां, श्विन्देरन्, श्विन्देथाः, श्विन्देयाथां, श्विन्दध्वं, श्विन्दे,
श्विन्दावहि क्षन्तव्यः श्विन्देय श्विन्देवहि श्विन्देमहि आशीर्लिङ्गे श्विन्द्यात् क्षन्तव्यः श्विन्दीशिष्ट श्विन्दीशीयास्तां श्विन्दीशीरन् श्विन्दीशिष्ठाः श्विन्दीशीयास्तां श्विन्दीशीध्वं श्विन्दीशीय श्विन्दीशीवहि श्विन्दीशीमहि ರೀತಿಯ ಆಶೀರ್ಲಿಂಗ ಲುಂಗಿ ಅಶ್ವಿಂದಿಷ್ಟ ಅಶ್ವಿಂದಿಷಾತಾಂ ಅಶ್ವಿಂದಿಷತ ಅಶ್ವಿಂದಿಷ್ಠಾಃ ಅಶ್ವಿಂದಿಷಾಥಾಂ ಅಶ್ವಿಂದಿಷ್ಠ್ವಂ ಅಶ್ವಿಂಧಿಷಿ ಅಶ್ವಿಂಧಿಷ್ವಹಿ ಅಶ್ವಿಂಧಿಷ್ಮಹಿ एवं रीत्या रूपाणि भवन्ति आशीर्लिङ्गः मध्यमपुरुषे मया कथं रूपाणि युक्तानि श्विन्दीशीष्ठाः श्विन्दीशीयास्तां श्विन्दीशीध्वम् एवम् अस्तु अग्रे लृङ्लकारः अश्विन्दिष्यत अश्विन्दिष्येताम् अश्विन्दिष्यन्त एवं खलु अश्विन्दिष्यथाः अश्विन्दिष्येथाम् अश्विन्दिष्यध्वम् अश्विन्दिष्ये अश्विन्दिष्यावहि अश्विन्दिष्यामहि इत्येवं रीत्या इमानि रूपाणि च अत्र सिद्ध्यन्ते सम्यक् अग्रे उच्यते वदीति नाम अग्रिमः धातुः उच्यते तत्र मूले वदि अभिवादनस्तुत्योः इति नाम अनयोः द्वयोः अर्थयोः वदि इति इदितधातुः अत्र प्रयुज्यते इति भावः अभिवादनार्थे स्तुत्यर्थे च कथयति व्याख्याता अभिवदनम् आशीर्वादः अभिवादनस्तुत्योः इति मूले दृश्यते परन्तु प्रकृते एतेन अभिवदनम् इति उच्यमानं वर्तते वस्तु अभिवादनम् इत्येव वक्तव्यं व्याख्यात्रापि अभिवादनम् आशीर्वादः अतः तत्र अभिवदनम् इति ल्युडन्तप्रयोगः अत्र यदि उच्यते तर्हि मूले किमन्तः यतोहि मूले तु अभिवादनस्तुत्योः तर्हि अभिवादन इति दृश्यते अतः यदि इदं प्रकाशनं भवतां हस्ते अपि अस्ति तर्हि तत्र व्याख्यायाम् अभिवादनं कुर्वन्तु इति अहं चिन्तयामि अस्तु अभिवदनम् आशीर्वादः तत्कारणभूतो व्यापारः प्रमाणादिरविधानं क्षन्तव्यः प्रमाणादिभिः क्षन्तव्यः प्रणामादिभिः अभिवादनम् इति नाम अभिवादनम् आशीर्वादः तत्कारणभूतः व्यापारः प्रणामादिभिः अभिवादनम् इत्युच्यते सम्यक् तस्मिन् अर्थे तादृश अभिवादनार्थे अथवा स्तुत्यर्थे तत्र अयं वदि इति धातुः प्रयुज्यते इदित् अस्ति अयमपि धातुः तत्र कथयति वन्दत इति इदित्वान्नुम् नाम इदित्वात् प्रकृते नुमागमः भवति इति वन्द इति धातुः सिद्धः भवति इति भावः सम्यक् तर्हि कथं रूपाणि मूले रूपद्वयमेव दत्तं ववन्दे वन्दते ववन्दे नाम लटः लिटः च रूपद्वयमेव प्रदत्तं वर्तते अन्यानि रूपाणि तु अस्माभिः स्वयमत्र साधनीयानि कथम् एकवारं लटः वदामः वन्दते वन्देते वन्दन्ते वन्दसे वन्देथे वन्दध्वे वन्दे वन्दावहे वन्दामहे लिटः ववन्दे ववन्दाते ववन्दिरे ववन्दिषे ववन्दाथे ववन्दध्वे ववन्दे ववन्दिवहे ववन्दिमहे लुट् वन्दिता वन्दितारौ वन्दितारः वन्दितासे वन्दितासाथे वन्दिताध्वे वन्दिताहे वन्दितास्वहे वन्दितास्महे लृट् वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते वन्दिष्यसे वन्दिष्येथे वन्दिष्यध्वे वन्दिष्ये वन्दिष्यावहे वन्दिष्यामहे लुट् वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देथां वन्दध्वं वन्दै वन्दावहै वन्दामहै इति ततः
लङ्लकारः अवन्दत अवन्देताम् अवन्दन्त अवन्दथाः अवन्देथाम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि। ततः तत्र विधिलिङ्लकारः वन्देत वन्देयातां वन्देहिरन् वन्देथाः वन्देयाथां वन्देध्वं वन्दे वन्देय वन्देवहि वन्देमहि। एवं खलु। ततः तत्र आशीर्लिङ्लकारः वन्दीषीष्ट वन्दीषीयास्तां वन्दीषीरन् वन्दीषीष्ठाः वन्दीषीयास्थां वन्दीषीध्वं वन्दीषीय वन्दीषीवहि वन्दीषीमहि। सम्यक्। ततः तत्र अग्रे लुङ्लकारः खलु। अवन्दिष्ट अवन्दिषाताम् अवन्दिषत अवन्दिष्ठाः अवन्दिषाथाम् अवन्धिष्ठ्वम् अवन्दिषि अवन्दिष्वहि अवन्दिष्महि। एवं रीत्या रूपाणि। ततः आशीर्लिङ्लकारः अवन्दिष्यत अवन्दिष्येताम् अवन्दिष्यन्त अवन्दिष्यथाः अवन्दिष्येथाम् अवन्दिष्यध्वम् अवन्दिष्ये अवन्दिष्यावहि अवन्दिष्यामहि। एवं सर्वेषु लकारेषु वन्दधातोः रूपाणि सिद्धानि भवन्ति। सम्यक्। ततः अग्रे धातुः वर्तते भदि कल्याणे सुखे च इति कथयति खलु। मूले भदि कल्याणे सुखे च कथयति। कल्याणं शुभक्रिया व्याख्याता कथयति। कल्याणं नाम शुभक्रिया, शुभः काचित् क्रिया। सुखं सुखी भावः, सुखं सुखी भावः इत्युच्यते। तयोः अर्थयोः अयं भदिः इति धातुः भवति इति भावः। सम्यक्। अग्रे कथयति भन्दते इति। तत्र भन्दते बभन्दे इति रूपद्वयं दत्तं वर्तते। व्याख्याता कथयति इति त्वान्नम् इति। भन्दते भन्देते भन्दन्ते भन्दसे भन्देथे भन्दध्वे भन्दे भन्दावहे भन्दामहे इत्येवं रूपं भवति। एवं किल। कल्याणं सुखम् इति अर्थद्वयं तत्र भवति। कथयति बभन्दे इति कथयति अभ्यासे भकारस्य जस् भावेन बकारः इति। एवं खलु। अभ्यासे चर्चा इत्यनेन सूत्रेण भकारस्य स्थाने बकारादेशः भवति। यथा तदेव बभूव इत्यादिषु कृतः तद्वत्। सम्यक्। तर्हि बभन्दे बभन्दाते बभन्दिरे। सम्यक्। परन्तु सत्यं सम्यक् सम्यक्। यतोहि बन्धधातुः भदि इति धातुं खलु पठन्तः स्मः। ततः द्विवचने बभन्दिषे बभन्दाथे बभन्दिध्वे बभन्दे बभन्दिवहे बभन्दिमहे इति लिट्लकारः। लुट्लकारः तत्र बन्दिता बन्दितारौ बन्दितारः बन्दितासे बन्दितासाथे बन्दिताध्वे बन्दिताहे बन्दितास्वहे बन्दितास्महे इति लुट्लकारः। तदनन्तरं लुटः अनन्तरं लृट्लकारः बन्दिष्यते बन्दिष्येते बन्दिष्यन्ते बन्दिष्यसे बन्दिष्येते बन्दिष्यध्वे बन्दिष्ये बन्दिष्यावहे बन्दिष्यामहे इति लृट्लकारः। लोट्लकारः बन्धताम् क्षन्तव्यं बन्धतां बन्देतां बन्धन्तां बन्धत्थाः। एवं खलु। नैव बन्धस्व बन्धेथां बन्देथां बन्धध्वं बन्दै बन्दावहै बन्दामहै। सम्यक्। लङ्लकारः अबन्धत अबन्देताम् अबन्धन्त अबन्धथाः अबन्धे अबन्धथाः अबन्धेत् अबन्देत्
थाम् अभन्दध्वम् अभन्दे अभन्दावहि अभन्दामहि इति लङ्लकारः। अधुना लिङ्लकारः भन्देत भन्देयातां भन्देरन् भन्देथाः भन्देयाथां भन्देध्वं भन्देय भन्देवहि भन्देमहि। समीचीनं। ततः इति तु लिङ्गः रूपाणि। इदानीम् आशीर्लिङ्गि रूपाणि कानि भवन्ति? भन्दिशीष्ट भन्दिशीयास्तां भन्दिशीरन् भन्दिशीष्ठाः भन्दिशीयास्तां भन्दिशीध्वं छन्दव्यः भन्दिशीध्वं भन्दिशीय भन्दिशीवहि भन्दिशीमहि इति इमानि च रूपाणि अत्र सिद्धानि भवन्ति। ततः तत्र अग्रे धातुः पठ्यते, तद् अधुना पश्यामः। कः धातुः अस्ति इति चेत् कथयति मदीति। एवं खलु मूले उक्तं खलु मदिमोदमदस्वप्नकान्तिगतिषु एषु अर्थेषु अयं धातुः प्रयुज्यते। कथयति मोदः सन्तोषः, मदो गर्वः। सन्तोषार्थे अपि अस्ति, गर्वार्थे अपि अयं धातुः प्रयुज्यते। अपि च स्तुत्यर्थे, स्वप्नार्थे, कान्त्यर्थे, गत्यर्थे च सम्यक् कथयति। मन्दते मूले रूपद्वयमेव वर्तते। मन्दते ममन्दे। मन्दते इत्यस्मिन् विषये कथयति इदित्वान्नुं, नाम नुमागमस्तु सर्वत्रापि भवत्येव। अतः मन्दते मन्देते मन्दन्ते मन्दसे मन्देथे मन्दध्वे मन्दे मन्दावहे मन्दामहे। अग्रे कथयति ममन्द इति, अर्थात् मूले ममन्दे इति रूपं लिट्लकारस्य प्रथमपुरुषस्य एकवचनस्य दत्तं वर्तते खलु। अतः कथयति नुमि सति संयुक्तहल्मध्यस्तत्वात् एत्वाभ्यासलोपौ नेति भावः। नाम प्रकृते मन्द इति नकारदकारयोः संयोगः भवति नुमः विधानानन्तरम्। अतः तादृशसंयोगे लब्धे तत्र असंयुक्तहल्मध्यस्थः न भवति अयम् अकारः। अतः एत्वाभ्यासलोपौ अपि न भवतः इति भावः। संयुक्त हल्मध्यस्थः भवति अत्र विद्यमानः अकारः। अग्रे कथयति स्पदीति। आं सः भिन्नः धातुः, परन्तु अन्यानि रूपाणि अपि तस्य एकवारं वदामः। आम् ममन्दे ममन्दाते ममन्दिरे ममन्दिषे ममन्दाथे ममन्दिध्वे ममन्दे ममन्दिवहे ममन्दिमहे। लुट् मन्दिता मन्दितारो मन्दितारः मन्दितासे मन्दितासाथे मन्दिताध्वे मन्दिताहे मन्दितास्वहे मन्दितास्महे। लट् मन्दिष्यते मन्दिष्येते मन्दिष्यन्ते मन्दिष्यसे मन्दिष्येथे मन्दिष्यध्वे मन्दिष्ये मन्दिष्यावहे मन्दिष्यामहे। लोट् मन्दतां मन्देतां मन्दन्तां मन्दथा क्षन्तव्यः मन्दस्व मन्देथां मन्दध्वं मन्दै मन्दावहै मन्दामहै। लङ् अमन्दत अमन्देताम् अमन्दन्त अमन्दथाः अमन्देथाम् अमन्दध्वम् अमन्दे अमन्देवहि अमन्दावहि अमन्दामहि। एवं किल लङि। आं ततः अग्रे लिङ् मन्देत मन्देयातां मन्देरन् मन्देथाः मन्देयाथां मन्देध्वं मन्देय मन्देवहि मन्देमहि। आशीर्लिङ्गि मन्दिशीष्ट मन्दिशीयास्तां मन्दिशीध्वं मन्दिशीय मन्दिशीयास्थां मन्दिशीध्वं मन्दिशीय मन्दिशीवहि मन्दिशीमहि। लुङ्लकारः अमन्दिष्ट अमन्दिषाताम् अमन्दिषत अमन्दिष्ठाः अमन्दिषाथाम् अमन्दिध्वम् अमन्दिध्वम् अमन्दिषि अमन्दिष्वहि अमन्दिष्महि इति लुङ्। एवं खलु। अमन्दिष्यत अमन्दिष्येताम् अमन्दिष्यन्त अमन्दिष्यथाः अमन्दिष्येत्थाम् अमन्दिष्यध्वम् अमन्दिष्ये अमन्दिष्यावहि अमन्दिष्यामहि इति लृङ् लकारः च भवति। सम्यक्। अग्रे उच्यते स्पदि किञ्चिच्चरणे इत्यस्ति। कथयति अकर्मकः
स्पन्दत इति मूले उक्तं खलु स्पन्दते कथयति इदित्वान् नुम् नाम इदितो नुम् धातोः इत्यनेन नुम् भवति सम्यक्। अतः स्पन्दते स्पन्देते स्पन्दन्ते स्पन्दसे स्पन्देथे स्पन्दध्वे स्पन्दे स्पन्दावहे स्पन्दामहे इति लट्। अग्रे कथयति व्याख्याता पस्पन्द इति मूले एकं रूपं लिटः प्रदत्तं खलु पस्पन्दे तत्र कथयति षट्पूर्वाः खयः इति अभ्यासे पकारः शिष्यते इति नाम स्पन्द स्पन्द ए पस्पन्द ए पस्पन्दे इति रूपं भवति इति भावः सम्यक्। कथं तर्हि रूपाणि पस्पन्दे पस्पन्दाते पस्पन्दिरे पस्पन्दिषे पस्पन्दाथे पस्पन्दिध्वे पस्पन्दे पस्पन्दिवहे पस्पन्दिमहे सम्यक्। पस्पन्दिता लुटि लुटि कथं पस्पन्दिता पस्पन्दितारो पस्पन्दितारः पस्पन्दितासा पस्पन्दितासे पस्पन्दितासाथे पस्पन्दिताध्वे ओहो क्षन्तव्यः एवं न स्पन्दिता स्पन्दितारो स्पन्दितारः एवं खलु स्पन्दितासे स्पन्दितासाथे स्पन्दिताध्वे स्पन्दिताहे स्पन्दितास्वहे स्पन्दितास्महे। लृटि स्पन्दिष्यते स्पन्दिष्येते स्पन्दिष्यन्ते स्पन्दिष्ये स्पन्दिष्यसे स्पन्दिष्येथे स्पन्दिष्यध्वे स्पन्दिष्ये स्पन्दिष्यावहे स्पन्दिष्यामहे। लोटि स्पन्दतां स्पन्देतां स्पन्दन्तां स्पन्दस्व स्पन्देथां स्पन्दध्वं स्पन्दे स्पन्दा क्षन्तव्यः स्पन्दै स्पन्दावहै स्पन्दामहै। मध्यमपुरुषे मया सम्यक् उक्तं खलु स्पन्दस्व स्पन्देथां स्पन्दध्वम्। अस्तु लङ्लकारः अस्पन्दत अस्पन्देताम् अस्पन्दन्त अस्पन्दथाः अस्पन्देथाम् अस्पन्दध्वम् अस्पन्दे अस्पन्दावहि अस्पन्दामहि सम्यक्। ततः अग्रे लिङ्लकारः विधिलिङ्लकारः स्पन्देत स्पन्देयातां स्पन्देरन् स्पन्देथाः स्पन्देयाथां स्पन्देध्वं स्पन्देय स्पन्देवहि स्पन्देमहि सम्यक्। तदनन्तरं आशीर्लिङ्लकारः स्पन्दिशीष्ट स्पन्दिशीयास्तां स्पन्दिशीध्वं स्पन्दिशीय स्पन्दिशीवहि स्पन्दिशीमहि एवं खलु। लुङ्लकारः स्पन्दिष्ट स्पन्दिषातां स्पन्दिषत स्पन्दिष्ठाः स्पन्दिषाथां स्पन्दिध्वं स्पन्दिषि स्पन्दिष्वहि स्पन्दिष्महि। लृङ्लकारः अस्पन्दिष्यत अस्पन्दिष्येताम् अस्पन्दिष्यन्त अस्पन्दिष्यथाः अस्पन्दिष्येथाम् अस्पन्दिष्यध्वम् अस्पन्दिष्ये अस्पन्दिष्यावहि अस्पन्दिष्यामहि। एवं लृङ्लकारे च प्रकृते रूपाणि भवन्ति इति भावः। समीचीनम्। तत्र अग्रे किं कथयन्नस्ति व्याख्याता इति पश्यामः। आम् अग्रिमं धातुं प्रति इङ्गितं करोति क्लिदीति एवं खलु। तत्र क्लिन्दते चैत्रं तत्र मूले उक्तं क्लिदिति क्लिदि परिदेवने इत्युक्तं खलु। कथयति परिदेवनशब्दं व्याचष्टे नाम परिदेवनशब्दस्य अर्थः कः भवति इति व्याचष्टे इति व्याख्यानं करोति मूले पश्यन्तु शोक इत्यर्थः नाम परिदेवनं नाम शोकः इति। स्मृत्वा क्लेशः शोकः तदाह क्लिदीति परन्तु ततः पूर्वं किमुक्तं सकर्मकः नाम अयं धातुः सकर्मकः अपि अस्ति इति भावः नाम सकर्मकः अस्ति। क्लिन्दते चैत्रम् एवं खलु व्याख्याता कथयति शोक स्मृत्वा क्लेशः शोकः तदाह सकर्मकः इति। क्लिन्दते चैत्रं नाम अतीतं चैत्रं स्मृत्वा क्लिश्नाति इत्यर्थः नाम अधुना नास्ति चैत्रः तं चैत्रं स्मृत्वा अधुना क्लेशम् अनुभवति। अतः क्लिदि धातुः एतादृशपरिदेवनार्थे भवति इति भावः उक्तः।
उक्तमेव इदित्वान्नुं भवति। अतः क्लिन्दते क्लिन्देते क्लिन्दन्ते क्लिन्दसे क्लिन्देथे क्लिन्दध्वे क्लिन्दे क्लिन्दावहे क्लिन्दामहे इत्यादीनि रूपाणि अत्र सिद्ध्यन्ति। लिटः आरभ्य रूपाणि अग्रिमपाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुहादिप्रकरणस्यास्य अस्माकं क्रमे अयं 52 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।